ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। ब्रह्मणे ब्राह्मणम्
क्षत्रायारण्यम् मरुद्वैश्यम् तपसे शूद्रम् तमसे तस्करम् नारकाय वीरहणम् पापने क्रीवम् आश्रयाय योगो कामाय पुरुषलो अतिकृष्टाय मागधम् सीताय सूतम् दत्ताय शैलोषम् ब्रह्माय सभाचरम् ब्रह्माय रेभम् परिष्ठाय भीमलम् अदाय कार्यम् आनन्दाय श्रीरघम् सुमदे कुमारी पुत्रम् मेधारी रथकारम् धैर्याय दक्षाणम् समाय कौलालम् मायाजी कामारम् रूपाय मणिकारम् शुभे वपम् सर्व्याय इषुकारम् हेत्यै धन्वकारम् कर्मणे ध्याकारम् शिष्टागदत्युसर्गम् सत्यभेमनगयम् अन्तकाय स्वनिधम् चन्द्रये दारम् गेहायोपपतिम् निर्वृत्यै परिवित्तम् आर्त्यै परिविधानम् राद्धैदिरोपतिम् पवित्राय भिषजम् प्रज्ञानाय नक्षत्रदर्शम् निष्कृत्यै वयसस्कारीम् फलाय पदाम् वर्णाय नोरुधम् नदेभ्यः ज्येष्ठाम् ऋषिकाभ्यो नैषादम् पुरुषव्याघ्राय दुन्मदम् तयोभ्य उन्मत्तम् गन्धर्वाप्सराभ्यो प्राप्यम् सर्पदेवजनेभ्यो प्रतिपदम् हवेभ्यः किदवम् निर्यदाय अकिदवम् विसादेभ्यो विदलकारम् चारुधानेभ्यः कण्टककारम् उत्सादेभ्यः कुब्जम् समुदेवामनम् स्वाभ्यः श्यामम् स्वप्नायान्धम् अधधनाय बधिरम् संज्ञाय स्मरकारीम् सकामाज्यायोपसदम् आशिक्षायेभ्यस्तिनम् उपशिक्षाय अभिप्रस्तिनम् मर्यादायेभ्यस्तमिवाकम् वृत्तयेस्तेन हृदयम् वैरहत्याय पिशुनम् वैत्यै क्षत्तारम् औवद्रष्टाय सङ्ग्रहीतारम् अलायानुचरम् भूम्ये परिष्कन्दम् प्रियाय प्रियवादिनम् अधिष्यास्वदादम् मेधाय वासफल्पूलीम् सकामाय रजयित्रीम् भायीदार्वाहारम् सभायाग्नेन्धम् कायस्य वृक्षायाभिषेक्तारम् श्रद्धस्य विष्टवाय पात्रनिर्णेकम् देवलोकाय पेशितारम् मनुष्यलोकाय प्रकरितारम् सर्वेभ्यो लोकेभ्यो उपसेत्तारम् अवत्यैवधायोपमन्थितारम् स्वर्गाय लोकाय भागदुघम् वैरिष्ठाय नागाय परिवेष्टारम् धर्मेभ्यो सितम् शिवायास्वरम् पुष्टिगोपालम् चैरुभेदबालम् कीर्त्यायाविपालम् त्रायैकीनाथम् शीलालाय सुराकारम् भव्याय गृहपम् त्रयसेवित्तधम् अध्यक्षाय नक्षत्रारम् अन्यवेयस्तापम् क्रोधाय विसरम् शोकायाभिसरम् उत्तोलविकोलाभ्याम् दक्षिणम् चोराय योक्तारम् क्षेमाय विमोक्तारम् वपुषेमानस्कृतम् शीलायाञ्जनीकारम् श्रीरिद्येकोशकारीम् यमायासु यम्यैयमसु अथर्वभ्योपलोकाम् संवत्सराय परिचारिणीम् परिवत्सरायाभिजाताम् यावत्सरायामस्कद्वरीम् यद्वत्सरायातीत्वरीम् वत्सराय विजर्जराम् सर्वान् सराय बलिग्नीम् तनाय वनपम् अन्यतोरण्यागतावपम्
शरयोभ्यो धीमदम् वेदसन्धाभ्यो दासम् उपस्थावरीभ्यो वैन्दम् यद्बलाभ्यः सौष्कलम् वाक्याय कैवत्तम् अवाक्याय मार्गारम् तीर्थेभ्य आन्दम् विगमेभ्यो मैनालम् स्वनेभ्यः कन्यकम् मुहाभ्यः किरातम् सानुभ्यो जम्भगम् पर्वतेभ्यः किम्बोरुषम् प्रतिश्रुत्याय रुदलम् घोषाय भगम् अन्ताय बहुवाजिनम् अनन्ताय मूकम् महादेवीनावादम् क्रोधाय दोनबद्धम् आक्रन्दाय दुन्दुभ्याघातम् अवरस्पराय सङ्घात्मम् रघुभ्यो जनसंधायम् सात्येभ्यश्चन्मम्नम् ीवत्सायै भोक्तसम् भोक्त्यै हरणम् अभोक्त्यै स्वभणम् वायै वाणिजम् वर्णाय हिरण्यकारम् विश्वेभ्यो देवेभ्यः सिद्धलम् पश्चाद्योगाय ग्रावम् प्रत्यैगणवादिनम् तिरध्या अवगल्भम् सकंसराय प्रच्छिदम् अधाय वग्गच्छलो मानभते वीणावादङ्गनगङ्गीताय चारुधेतावुल्याम् धर्माय भगवतीम् स्वनोद्भङ्ग्रामण्यम् पाणिसङ्घातम् वृत्ताय मेधायानुप्रोसगम् आनन्दाय दलभम् अक्षराजाय कृपम् कृताय सभाविनम् वेदाय आदिनवदर्शम् तापराय वहिस्सदम् कलये सभास्थानम् सुष्कृताय सकाचार्यम् अध्वने ब्रह्मचारिणम् पिशाचेभ्यः सीतकम् पिपासाजी गोव्यच्छम् निररते गोघातम् सुधे गोविगत्तम् क्षतृष्णाभ्यान्तम् योगाम् विगन्तम् मागुं सम्भिक्षमाणमुपतिष्ठते भूम्यै पीठसर्पिणमालभते अग्नयेगं सदम् वायवेदाण्डालम् अन्तरिक्षाय वदंसनप्तिनाम् विवेखलतिम् सूर्याय हरियक्षम् चन्द्रमसे मिन्मिलम् नक्षत्रेभ्यः किदासम् अन्ये शुक्लम् पिङ्गलम् साक्षियै कृष्णम् पिङ्गाक्षम् वाचे पुरुषमालभते प्राणमपानं व्यानमुदानगं समानन्तान् वायवे सूर्याय चक्षुरालभते मनश्चन्द्रमसे दिग्भ्यः श्रोत्रम् प्रजापतये पुरुषम् अधैतानरूपेभ्यः आलभते अधिकृतमतिदीर्घम् अधिकृशमत्यगंसलम् अतिशुक्लमधिकृष्णम् अधिक्लग्नमधिलोमधम् अधिकिरीटमधिदन्तुरम् अतिमिर्मिरमधिमेमिषम् आदायै जामिम् प्रतीक्षायै कुमारीम् सत्यम् प्रपद्ये श्रुतम् प्रपद्ये अमृतम् प्रपद्ये प्रजापते प्रजान्तनवमनात्ताम् प्रपद्ये इदमहं पञ्चदशेन वज्रेण सुषन्तम् भ्रातव्यमवक्रामामि योऽस्मान् द्वेष्टि यञ्जवयम् विष्मः भूभुवः हें प्रभवाच अभिद्रवः अभिद्नन्तो घृताच्या देवाञ्जिगादिहुम्नयो अग्नाय हि वीतये ज्ञानाहव्यदादये निहोदा दक्षिणरेति नारमिद्भिरङ्गिरः घृतेरनवधयामसि जगाच्छावीक्ष्य तनप्रसुश्रवाय्यम् अच्छादेव विवाससि सहरज्ञे सुवीर्यम् ईडेन्यो नमस्य स्थिरः समागं शिरसतः तमग्निरुध्यते वृषाः वृषा अग्निः समिध्यते तस्योदेव वाहनः जगमहविष्मन्त ईदते
षणन्त्वा वयं वृषन्ने ईशानस्य धीमहि अग्ने दीप्यतं बृहदे अग्निन्दोतं वृणीमहे औदारं विश्ववेदसम् अस्य यज्ञस्य सुकृतं समित्यमानाध्वरे अग्निः पावकयीज्यः ओजसे शस्त्रमीमहे समिद्धो अग्नाहुता देवानयक्षे स्वधरा स्वगमहेऽव्यवालसि आयुः चतुर्वत्सरा अग्निम्प्रयत्यधरे गृणेद्धगोहत्यवाहतम् त्वं वरुणौतमित्रो अग्ने त्वां वर्धन्ति मतिभिर्वसिष्ठाः वेम सुषननानि सन्तो यूयं पात स्वस्तिभिः सदा नः अग्ने महागम् असि ब्राह्मण भारत असासौ देवेद्धमन्विद्धः विशिष्यतो विज्ञानमयितः कविशस्तो ब्रह्मसगं विदघृताहवनः गणेर्यज्ञानाम् तदेरद्धराणाम् अतोत्तोहतात् तोन्नरहव्यवात् आस्वात्रं जुहोद्देवानाम् कमसो देवपानः रागो इवाग्नेरेमिर्देवागस्त्वं परिभूरसि आवह देवानयजमानाय अग्निमग्न आवह सोममावह अग्निमावह प्रजापतिमावह अग्ने सोमावावह इन्द्राग्नि आवह इन्द्रमावह महेन्द्रमावह देवागम आज्यवागम आवह अग्निगम होत्रायावह स्वं महिमानमावह आदाग्ने देवानवः श्रूयजात यजजातवेदः अग्निर्होतावेद्वग्निः होत्रमेतुप्रावित्यं स्वावयं साधुतेजमानगदेवता गजवतीमध्वर्यो सुजमास्य स्वा देवादिवं विश्ववाः श्रीरामहे देवागुं ईळेज्ञाने नमस्याम नमस्यामे यजामयज्ञयामे समिधाग्नाज्यस्य वियन्तो अनोनपादग्नाज्यस्य वेदो निराग्नाज्यस्य वियन्तो बहिर्ग्नाज्यस्य वेदो स्वाहाग्ने स्वाहा सोमं स्वाहाग्ने स्वाहा प्रजापतिं स्वाहाग्नि सोमो स्वाहेन्द्राग्ने स्वाहेन्द्रं स्वाहा महेन्द्रं स्वाहा देवागम आज्यपान स्वाहाग्निगम होत्राजुस्माः अग्नाज्यस्य वियन्तो अग्निर्वृत्राणि जङ्घनते सविधस्य वैज्ञया समिधः शुक्राहुतः विधानो अग्निराज्यस्य वेदो स्वगं सोमासि सत्पतिः स्वगं राजोतवृत्रः त्वं भार्यो असि कतुः विधानः सोमाज्यस्य हविषो वेद अग्निपुत्रेण जन्मना शुम्भानस्तनुवग्रस्वा कविर्विप्रेण वावृधे विधानो अग्निराज्यस्य वेदो सोमगेर्भिष्टामयं वर्धयामो वजो विदः आविषा सोमाज्यस्य हविषो वेदो अग्निर्मोद्धादिवक्खपद पदे पृथिव्यायाम् उपागमनेदागमसि जिन्वति भवा यज्ञस्य रजसस्तनेता यज्ञानियोभिस्तजसे शिवाभिः विमोर्धानन्दधिषेषु वर्षाम् तिक्वामग्ने च कृषे हव्यवाहम् प्रजापतेन त्वदेतान्यन्यः विश्वाजातानि परिता बभूव यत्कामास्तेजोमस्सन्नास्तु पयज्ञस्यामपरजयोरयीणाम् तवेदपुत्रः समादरम् भुवत्स भुवत् पुनर्मघः स
सद्यामोन्नादन्तरिक्षगोचरसुरः सविश्वावो अभवत् स अभवत् अग्ने सोमासवेदसा सहो जीवनदङ्गिरः सन्देवत्यावभूवधूः शिवमेतानि दिव्योजनानि अग्निश्च सोमसक्रतो अधत्तम् शिवगं सिन्धोगमभिदस्तेरवज्यात् अग्ने सोमावमञ्चदङ्घ्रिभेतान् इन्द्राग्निरोचनादिवः परिवाजेषु भूषधः तद्वाञ्चेति प्रवीर्यम् स्न्यथाकृतमपसमादिवाजम् इन्द्रायो अग्निसौरिपर्याय यज्जन्तावरव्यस्य भूरे सहस्तमासहसा वाजयन्ता तेन्द्रधानसिगमनये सदित्वानगौंसदासहम् परिष्ठमूर्तये भरा हिरेवरोः दशत्रून् ज्येष्ठतेषुसगिहरातिरस्तु इन्द्राभरदक्षिणे नामसूनि पतिसिन्धो नामसि रेवतीना महागो इन्द्रो योजसा पर्जन्यामृतिभागमिव सोमेर्वत्सस्य वावृधे महागो इन्द्रो जवदाचर्षनिप्राः पुरद्विवरः अमिनस्वहाभिः अस्मत्प्रियक्वावृधे वीत्याय पुरोवृतस्वकृतः कर्तृभिर्भूत् यत्रेहि देवागमो सदाय विद्धा चिद्वागो रतो गौरपते देह ये दैव्यार्पिजस्तेभिजक्ते भगंहदृढामस्याय जिष्ठः अग्निग्रस्वेत्यग्राम् अयारग्ने प्रियाधामानि अया सोमस्य प्रियाधामानि अयाग्ने प्रियाधामानि अया प्रजापते प्रियाधामानि अयारग्ने होमय प्रियाधामानि अयारिन्द्राग्नियो प्रियाधामानि अयारिन्द्रस्य प्रियाधामानि अयामहेन्द्रस्य प्रियाधामानि अया प्रियाधामानि यशग्नेरोदु प्रियाधामानि यक्षत्वं महिमानम् आयजधामेत्यायुषः जातवेदाः सदागं हविः आग्नेयस्य विशो अध्वरस्य होतः पावकसो देवेत्यगमिहि यद्वा तथागजातिमहिनावियद्भोः हव्यावहयवे गजाते अस्या बहुहुतमोरसन्तरगं सह पृथिव्या स्वमानसन्तरगं सह पृथिव्या क्वयता बहुतं वामदेव्यगं सहान्तरिक्षेण वामदेव्यगं सहान्तरिक्षेण क्वयता बहुतं बृहत्सह दिवा उपमा बृहत्सह दिवा क्वयता बहुधा सप्तहोत्राः उपमा सप्तहोत्राः क्वयन्ता बहुधा धेनुस्सह ऋषभा उपमा धेनुस्सह ऋषभा क्वयता बहुधा भक्षस्सखा उपमा भक्षस्सखा क्वयता बहुधा बहुधा बहुतेडा अस्माकम् इडा क्वयताम् इडा बहुधा बहुतेडा घृतपति मैत्रावरुणे ब्रह्मदेव घृतमुपहूताम् दैव्याध्वर्यव उपहूताः बहुधा मनुष्याः इमै यज्ञवान् ये यज्ञपतिं वर्धान् वो देद्यावा पृथिवी ऊर्ध्वगे ऋतावरी देवी देवपुत्रे बहुतो यं यजमानः उत्तरस्यां देवयज्ञायामुपहूतः भूयसि हविष्करणमुपहूतः दिव्येधामन्नुपहूतः
इदं मे देवा हविर्युषन्तामिति तस्मिन्नुपहूतः विश्वमस्य प्रियमुपहूतम् विश्वस्य प्रियस्योपहूतस्योपहूतः वेदो देवो नराधगंसः वसुवने वसुधेयस्य वेदो देवो अग्निस्विष्टकृते शुद्धविना मन्द्रकविः सत्यमन्नाय होदा होदराय जीयान् अग्नेयान् देवानयात् यागम् अभिप्रेः एते होत्रे अमत्सता तागुंसनुषीगोत्रान् देवङ्गमाम् दिवि देवेषु यज्ञमेर एम शिष्टकृच्छाग्ने होता भोः वसुवने वसुधेयस्य नमो भाग्येभिः इदन्या वा पृथिवी भद्रमभूत् आत्मसूक्तवाकम् उत नमो वाकम् विद्यात्मसूक्तोच्चमग्ने स्वगंसोक्तवागसि उपश्रुतो दिव पृथिव्योः वोमन्वदेस्मिन् यज्ञे यजमानद्या वा पृथिवीस्ताम् सङ्गये जीरदानो अत्र स्नु अप्रवेदे पुरुगव्योति अभयङ्कृतौ वृष्टिद्या वा रीत्या वा सम्भवो मयो भुवो ओजस्वती च वयस्वती च सोपचरणाजस्वधिचरणाज तयोराभिः अग्निरिदगं हविरजुषता अवेवृधमहोज्याय कृता सोम इदगं हविरजुषता अविवृधतमहोज्याय कृता अग्निरिदगं हविरजुषता अविवृधतमहोज्याय कृता प्रजापतिरिदगं हविरजुषता अविवृधतमहोज्याय कृता अग्नि सोमाविदगं हविरजुषेताम् अविवृधेतां महोज्याय क्राता इन्द्राग्नि इदगं हविरजुषेताम् अविवृधेतां महोज्याय क्राता
इंद्र इदगं हविरजुषता अभिवृधतमहोज्याय कृता महेन्द्र इदगं हविरजुषता अभिवृधतमहोज्याय कृता देवाज्यमजुषन्ता अभिवृधन्तमहोज्याय कृता अग्निर्होत्रेणेदं हविरजुषता अभिवृधतमहोज्याय कृता अस्यामृतद्धोत्रायां देवङ्गमायाः तच्छय्योरावृणीमहे कातुं यज्ञाय कातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तद्विपदे सञ्जतुष्पदे आप्यायस्व सन्दे यः त्वष्टारमग्रियन्तन्नस्तु दीपम् देवानां पत्नीरुषतीरवन्तु नः रावन्तु नः तुजयेवासादये या पार्थिवासो या अपामपि व्रते प्राणो देवी स्वहवा शर्म यच्छता लग्नामियन्तु देवपत्नीः यस्मिनीराट् आरोदसी वरुणानि शृणोतु पियन्तु देवेर्यऋतर्जनीनाम् अग्निर्होता गृहपतिः स राजा विश्वावेदजनिमा जातवेदाः देवानामुदयामर्त्यानाम् प्रयजतामि वयमुत्वा गृहपते जनानाम् अग्ने अकर्म समिधा बृहन्तम् अस्थूरिणो गार्हपत्यानि सन्तो दिग्मेन नस्तेजसा सगंसिषाद्धि उपहूतकमरथं तदकं सह पृथिव्या उपमारथं तदकं सह पृथिव्या क्वयताम् उपहूतं वामदेव्यकं सहान्तरिक्षेण पमा वामदेव्यकं सहान्तरिक्षेण क्वयताम् उपहूतं बृहत्सह दिवा वमा बृहत्सह दिवा क्वयताम् उपहूता सप्तहोत्रा वमा सप्तहोत्रा क्वयन्ताम् उपहूता धेनुः ऋषभा वमा धेनुः ऋषभा क्वयताम् उपहूतो भक्षः सखा वमा भक्षः सखा क्वयताम् उपहूता इडोपहूता उपहूतेना उप अस्माकम् इडा क्वयता इडोपहूता उपहूतेना महानवी घृतपति मैत्रावरुणे ब्रह्मदेवकृतमुपहूतम् दैव्यास्थर्यव उपहूताः उपहूता मनुष्याः ये इमै यज्ञमवाने ये यज्ञपत्नीं वर्धाने उपहूतेत्या वा पृथिवी पूर्वजेर्दावरी देवी देवपुत्रे उपहूतेयं यजमाना इन्द्राणी वा विधवा अदितिरिवसुपुत्रा उत्तरस्यां देवयज्ञायामुपहूता भूयसे हविष्करण उपहूता दिव्येधामन्नुपहूता इदं मे देवा हविद्युषन्तामिति तस्मिन्नुपहूता विश्वमस्या प्रियमुपहूतं विश्वस्य प्रियस्योपहूतस्योपहूता अञ्जन्ति त्वामध्वरे देवयन्तः वनस्पते मधुना दैव्येन यदोर्ध्वस्तिष्ठात् द्रविणेह दत्तात् यद्वाक्षयो मातुरस्य उपस्थे उच्छयस्व वनस्पते पश्मन् पृथिव्या अधि सुमितिमीयमानः वर्चोधायज्ञवासे समेध्यस्य श्रयमानः पुरस्तात् ब्रह्मवन्वानो अजरगुं सुवीरम् आरे अस्मदमतिं बाधमानः उच्छ्रयस्व महते सौभगाय ऊर्ध्वभूषण ऊतये
तिष्ठा देवो न सविता प्रोद्भवाजस्य सनिधाय रञ्जिभिः वाघभ्यर्विक्वयामहे प्रोद्भवनप्ताक्यमसो निकेतुना विश्वगमसमत्रिनन्दः सुधीरवोर्ध्वाञ्चरथागजीवसे पिता देवेषु नोदुवः जातो जायते सुदिनत्वे अह्नाः समर्या विदधे वर्धमानः पुनन्ति धीरा अपसो मनीषा एवया विप्रौदयर्शिवाचम् वासवासा परिवीत आगाधे भवति जायमानः तन्धीरास कवय उन्नयन्ति स्वाधियो मनसा देवयन्त्रः सुराजा अमर्त्यः गदनिर्निक्ष्वाहुतः अग्निर्यज्ञस्य हव्यवाट् सकं समाधो यरसृजः साधिया यज्ञवन्तः आचक्रुरग्निमोदये संवरुणौत मित्राग्ने तां वर्धन्ति मतिभिर्वसिष्ठाः वेवशुषुषणानि सन्तु योऽयं पादस्वस्तिभिः सदा नः होतायक्षरग्निगमिधासमिद्धन्नाभावधुर्याः सङ्गते वामस्य दिवशिरस्तदेवेत्वाच्यस्य होतजगजा होतायक्षत्तनो नवसहितेर्गर्भं भुवनस्य गोपाम् मध्वाद्य देवो देवेभ्यो देवयानान् वसो अनग्रुवेत्वाद्यस्य होतर्यजा होतायक्षन्नरासगं सन्दुसत्सन्देगप्रनेत्र गोभिर्वभावान् स्यात् वीरैः शक्तिवान् रथैः प्रथमजा वैरण्ये चन्द्रेवेत्वाद्यस्य होतर्यजा होतायक्षदग्निमिडयीडितो देवो देवानो आवक्षद्भूतो हव्यवाडमूरः उपेमं यज्ञमुपेमान् देवो देवहोतिमवतु वेत्वाद्यस्य होतर्यजा होतायक्ष बर्हिस्तुष्टरीमोऽन्नम्रता अस्मिन् यज्ञे विजप्रजप्रसदागस्वादस्थं देवेभ्यः देवेन दर्जवसवो रुद्रादित्यास्वदन्तो यमिन्द्रस्यास्तु वेत्वाद्यस्य होतजगजा होतायक्षदुरर्श्वाकवश्यो दोषधावनीरुदादाभिर्गिहताम् विपक्षोऽभिश्रयन्ताम् सुप्रायणा अस्मिन् यज्ञे विश्रयन्तां तावृधो वियन्त्वाच्यस्य होतजगजा होतायक्षदशानक्ता बृहति विवेषु सान्द्रपतिभ्यो योनिं कृण्वाणे यज्ञस्वयमाने इन्द्रेण देवैरेदं बर्हिस्ते ददा पीतामाज्यस्य होतजगजा होतायक्षद्दैव्या होतारा मन्द्रावोतारा कवि प्रचेतसा श्वेत्तमज्जान्यकरदिशास्त्वभिगोत्रमन्यवूर्जा सदवसेवं यज्ञं दिविदेवेषु धत्तां पीतामाज्यस्य होतर्यजा होतायक्षतिस्रो देवी नपदामपस्तमाच्छेद्रमज्येदमवस्तन्वताम् देवेभ्यो देवी देवमपवियन्त्वाज्यस्य होतर्यजा होतायक्षत्वश्चामदिष्टमभागणोदे दोधां मिश्रवसंयोधां पुनरोपमकामकरितरमसपोणं स्वीरो वीरै वेत्वाज्यस्य होतर्यजा होतायक्षद्वनस्पतिमपावस्रक्षद्धियो दोषारकं सरमन्नरः स्वधात्स्वधे निरुरदसाद्य देवो देवेभ्यो हव्यामाक्वेत्वाज्यस्य होतर्यजा होतायक्षरग्निग्स्वाहाज्यस्य स्वाहा मेधस्वाहा स्वाहागदीनां स्वाहाभ्यसौक्रीणां स्वाहायवानुहाज्यरान् स्वाहाग्निगोप्राद्युषानाद्यस्य वियन्तो होतर्यजा रोचमानशोभमान कल्याणाः
देवो देवानगजसजातवेदः आचवः मित्रमहश्चिकित्वान् सन्दोतः कविरसि प्रचेताः तनूनवात्मसरदस्य यानान् मध्वासमञ्जान् स्वदया सुजुपा अन्नानि दीभिरुतगैत्यवृन्दान् देवत्रा च गृणुष्यध्वरन्नः रासगंसस्य महिमानमेषा स्वस्तोषामयजस्य यज्ञैः ते शुचयोधिगन्धाः सदन्तु देवाहन्मयानि हव्या आयुक्वानयीद्यो वन्द्यस्य आयाक्यग्ने वसुभिः सजोषाः त्वं देवानामसि यक्वहोता सेनानीक्षिषुतो हिदीजाने प्राचीनं मरिः प्रतिशा पृथिव्याः हस्तोरस्यावृज्यते अग्रे अह्नाः यो प्रथते वितरं वरीयः देवेभ्यो अधिजयेस्यो नम् यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशैर्षण्याः प्राणाः प्राणादीक्षा प्राणिरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि विष्णुं प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा Oh.